श्रीमहालक्ष्मी अष्टोत्तरम् ॐ प्रकृत्यै नमः ॐ विकृत्यै नमः ॐ विद्यायै नमः ॐ सर्वभूतहितप्रदायै नमः ॐ श्रद्धाय नमः ॐ विभूत्यै नमः ॐ सुरव्यै नमः ॐ परमात्मिकायै नमः ॐ वाचे नमः ॐ पद्मालयायै नमः ॐ पद्मायै नमः ॐ शचये नमः ॐ स्वाहायै नमः ॐ स्वदायै नमः ॐ सुदा वत्यै नमः ॐ आदित्यै नमः ॐ ॐदित्यै नमः ॐ दीप्ताय नमः ॐ वसुधाय नमः ॐ वसुधारिण्यै नमः ॐ कमलाय नमः ॐ कान्ताय नमः ॐ कामाक्ष्य नमः ॐ क्रोधसम्भवायै नमः ॐ अनुग्रहप्रदायै नमः ॐ बुद्धये नमः ॐ अनगायै नमः ॐ हरिवल्लभायै नमः ॐ अशोकाय नमः ॐ अमृतायै नमः ॐ दीप्तायै नमः लोकशोकविनाशिन्यै नमः ॐ धर्मनिलयायै नमः ॐ करुणायै नमः ॐ लोकमात्रे नमः ॐ पद्मप्रियायै नमः ॐ पद्महस्तायै नमः ॐ पद्माक्षै नमः ॐ मसुन्दर्यै नमः ॐ पद्मोद्भवायै नमः ॐ पद्ममुख्यै नमः ॐ पद्मनाभप्रियायै नमः ॐ रमायै नमः ॐ पद्ममालाधराय नमः ॐ देव्यै नमः ॐ पद्मिन्यै नमः ॐ पद्मगन्धिन्यै नमः पुण्यगन्धाय नमः ॐ सुप्रसन्नायै नमः ॐ प्रसादाभिमुख्यै नमः ॐ प्रभायै नमः ॐ चन्द्रवदनायै नमः ॐ चन्द्रायै नमः ॐ चन्द्रसहदर्यै नमः ॐ चतुर्भुजायै नमः ॐ चन्द्ररूपाय नमः ॐ इन्दिराय नमः ॐ इन्दुशीतलाय नमः ॐ आह्लादजनन्यै नमः ॐ पुष्यै नमः ॐ शिवायै नमः ॐ शिवत्यै नमः ॐ सत्यै नमः विमलायै नमः ॐ विश्वजनन्यै नमः ॐ पुष्टये नमः ॐ दिद्रनासि नमः ॐ प्रीतिपुष्करिण्यै नमः ॐ शान्तायै नमः ॐ शुक्लमाल्याम्बरायै नमः ॐ श्रय नमः ॐ भास्कर्यै नमः ॐ बिल्वनिलयायै नमः ॐ वरारोहायै नमः ॐ यशस्विन्यै नमः ॐ वसुन्दराय नमः ॐ उदाराङ्गायै नमः ॐ हरिण्यै नमः ॐ हेममालिन्ये नमः ॐ धनधान्यगर्ते नमः ॐ सिद्धये नमः ॐ स्त्रैणसौम्याय नमः ॐ सुभप्रदाय नमः ॐ नृपवेश्मगतानन्दायै नमः ॐ वरलक्ष्म्यै नमः ॐ वसुप्रदाय नमः ॐ शुभायै नमः ॐ हिरण्यप्राकाराय नमः ॐ समुद्रतनयायै नमः ॐ जयाय नमः ॐ मङ्गलाय देव्यै नमः ॐ विष्णुपक्षस्थलस्थिताय नमः ॐ विष्णुपत्यै नमः ॐ प्रसन्नाक्ष्यै नमः ॐ नारायणसमाश्रिताय नमः ॐ दारिद्र्यध्वंसिन्यै नमः ॐ देव्यै नमः ॐ सर्वोपद्रववारिण्ये नमः ॐ नवदुर्गायै नमः ॐ महाकाल्यै नमः ॐ ब्रह्मविष्णुशिवात्मिकायै नमः ॐ त्रिकालाज्ञसम्पन्नाय नमः ॐ श्रीभुवनेश्वर्यै नमः श्रीमहालक्ष्मी अष्टोत्तमसतनामवलिसम्पूर्णम्